नमस्कारः। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। अहमस्मि जवाहरलालः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागे सहायक आचार्य पदे नियुक्तोऽस्मि। अहमद्य दार्शनिक साहित्य परिचयान्तर्गते आचार्य वल्लभस्य सिद्धान्तमनुसृत्य विचारं कुर्मः। तत्र आदौ प्रस्तावना प्रस्तूयते। दृष्टिविषयकरणमेव दर्शनम् इति भावव्युत्पत्त्या दृशिरिप्रेक्षणे ल्युटि च कृते निष्पन्नोऽयं दर्शनशब्दः। यस्यार्थः प्रेक्षणं दर्शनम् इति। दृश्यते अनेन इति दर्शनम् इत्येव करणव्युत्पत्त्या दर्शनानां दर्शनग्रन्थानां दार्शनिकानां च अन्वयो दृश्यते। प्राक्तनाः आचार्याः 12 दर्शनानि आमनन्ति। तेषु भेदकारणं किम् इति जिज्ञासायाम् उच्यते वेद सिद्धांत स्वीकरण अस्वीकरणम् इति। तथा ही अस्ति वेदोदितो लोको मतिर्येषां त आस्तिकाः, नास्ति वेदोदितो लोको मतिर्येषां त एव ते। भारतीय दर्शनेषु अपि वेदांत दर्शनस्य स्थानम् अत्यन्तमेव मूर्धन्यं वर्तते। वेदांत दर्शनस्य नैके संप्रदायाः सन्ति। तेषु आचार्य शंकर प्रवर्तितः अद्वैत संप्रदायः, अथ च आचार्य शंकरस्य अद्वैत सिद्धान्तातिरिक्तं वेदांत दर्शनस्य वैष्णव संप्रदायेषु आचार्य रामानुजस्य विशिष्टाद्वैत संप्रदायः, आचार्य निम्बार्कस्य द्वैताद्वैत संप्रदायः, आचार्य माध्वस्य द्वैत संप्रदायः द्वैतवादः वा, आचार्य वल्लभस्य शुद्धाद्वैतवादः, आचार्य श्रीकंठस्य शैव विशिष्टाद्वैतवादः, आचार्य चैतन्यस्य अचिन्त्य भेदाभेदवादः च प्रमुखाः सन्ति। येषु संप्रदायेषु अपि अद्वैतवत् प्रस्थानत्रयस्य नाम श्रुतिप्रस्थानं, स्मृतिप्रस्थानं, सूत्रप्रस्थानं च एतत्त्रयस्य प्रामाण्यं वरीवर्ति। उपनिषद, गीता, ब्रह्मसूत्राणां विश्लेषणेन आचार्य शंकरेण अद्वैतवादः प्रतिष्ठापितः। एवं वैष्णवाचार्यैरपि प्रस्थानत्रयेण सह भागवतमपि स्वस्वसिद्धान्त प्रतिपादनाय साधनरूपेण अंगीकृतम्। सर्वेषु वैष्णव संप्रदायेषु श्रुतेः मुख्य प्रतिपाद्यस्य ब्रह्मणः सगुणेश्वर रूपेण विवेचनं वर्तते। स एव ईश्वरः उपासकेभ्यः जीवेभ्यः मोक्षं ददाति इति तेषां मतं वर्तते। येषु वैष्णव संप्रदायेषु आचार्य वल्लभस्य संप्रदायः शुद्धाद्वैतवादः रुद्र संप्रदायेन संबद्धः वर्तते। अस्मिन् शुद्धाद्वैत संप्रदाये ब्रह्म शुद्धाद्वैतम् अर्थात मायारहितं शुद्ध ब्रह्म उक्तं वर्तते। अर्थात ब्रह्मणि स्वगत शुद्धता वर्तते। अथ च माया संबंध रहिते शुद्ध ब्रह्मणि जगति च अद्वैतं वर्तते। कार्य कारण रूपेण ब्रह्म शुद्धम वर्तते। तथा ही
माया संबंध रहितं शुद्धमित्युच्यते बुधैः कार्य कारण रूपम ही शुद्धम ब्रह्म नमायिकम। यद्यपि वल्लभाचार्यः वेद उपनिषद गीता ब्रह्मसूत्र भागवतानां व्याख्यानेन स्वमतस्य उपस्थापनम् अकरोत्, तथापि तेषां मतमासीत् यत् उपर्युक्तेषु स्रोतो ग्रन्थेषु उत्तरोत्तराणां प्रामाण्यं वर्तते एव। एवं वक्तुं शक्यते यत् शुद्धाद्वैत वेदांत संदर्भे वल्लभाचार्येण भागवतोपरि रचितायाः सुबोधिनी टीकायाः महत्त्वम् अधिकं वर्तते। दर्शनशास्त्रे भक्तेः निरूपणं श्रीमद्भागवतादधिकं न कुत्रापि प्राप्यते। अतएव आचार्य वल्लभः श्रीमद्भागवतस्य प्रामाण्यं महत्वाधायकं च स्वीकरोति। श्रीवल्लभाचार्यः व्यासकृत ब्रह्मसूत्रोपरि अणुभाष्यम् इति नाम्ना वैदुष्यपूर्णं भाष्यं विलिख्य शुद्धाद्वैत ब्रह्मवादाख्यं दार्शनिकं सिद्धान्तं प्रतिष्ठापितवान्। अनेन आचार्य वल्लभः आचार्य शंकरस्य अद्वैतवादं निराकरोति। तत्र यो हि अणुशब्दस्य प्रयोगः आचार्येण कृतः तत्र विदुषां मतं वर्तते यत् आचार्यैः ब्रह्मसूत्रोपरि भाष्यद्वयं प्रणीतमासीत्। एकं बृहद्भाष्यम् अपरम् अणुभाष्यम् इति। एवं प्रतीयते यत् बृहद्भाष्यं सम्प्रति नोपलभ्यते, अणुभाष्यं च तस्यैव बृहद्भाष्यस्य संस्करणं वर्तते। यतो हि आचार्य वल्लभेन श्रीमद्भागवतेपि एका सुबोधिनीति नाम्ना बृहती टीका कृता, अपरा च सूक्ष्मा टीका लिखिता। तत्र भाष्येषु वल्लभाचार्यः दार्शनिक तथ्यानां परिज्ञानाय शब्दस्यैव प्रामाण्यं स्वीकरोति। एतेषां मते ब्रह्म मायारहितत्वात् शुद्धं वर्तते। तच्च ब्रह्म सच्चिद आनंद युक्तं तदेव वेदानां प्रतिपाद्यम्। तद ब्रह्म स्वसंधिनी शक्त्या सतः संचित शक्त्या चितः ह्लादिनी शक्त्या च आनंदस्य आविर्भावं करोति। सः पूर्ण पुरुषोत्तमः शाश्वतः सर्वव्यापकः वर्तते। अतएव स एव कर्ता भोक्ता अस्य जगतः निमित्तोपादान कारणं च वर्तते। सः अविकृतः परिणामः, अतः स्वात्मानं जगत रूपेण आविर्भावयति। अस्मिन् मते ब्रह्मैव एकं तत्वं जड़ जीवात्मकं जगद्रूपं कार्यमपि ब्रह्मैव। ब्रह्म स्वेच्छयैव स्वानंद रूपं तिरोहति जीव रूपेण च परिणमते। चैतन्य गुणं च तिरोहित्य जड़ जगद रूपेण परिणमते। यतो हि तद् ब्रह्म जीव जगद रूपेण परिणमदपि अविकृतमेव तिष्ठति। अतः अयं सिद्धान्तः अविकृत परिणामवाद नाम्ना स्वीक्रियते। जीवः जगच्च तस्यैव ब्रह्मणः अंशभूते ब्रह्म च अंशी वर्तते। सच्चिदानंद गुणानाम् आविर्भावः तिरोभावः चैव विविध रूपाणां कार्य प्रपंचानां कारणं वर्तते। ब्रह्मैव आविर्भाव दशायां कार्यं वर्तते, तिरोभाव दशायां च कारणं वर्तते। अतएव कार्य कारणयोः शुद्धाद्वैतं प्रवर्तते। वल्लभ वेदान्तस्य वैशिष्ट्यम्। आचार्य वल्लभः एकेश्वरवादं सर्वेश्वरवादं च स्थापितवान्।
वल्लभ वेदान्तस्य प्रमुखं वैशिष्ट्यं ब्रह्मणः रसपूर्णत्वं सर्वविरुद्ध धर्माश्रयत्वं च वर्तते। तस्य ब्रह्मणः रूपत्रयं वर्तते। आधिदैविकं रूपं, परब्रह्म स्वरूपम, आध्यात्मिकम रूपम, अक्षर ब्रह्म स्वरूपम, अंतर्यामी रूपम ब्रह्म स्वरूपमिति। ब्रह्मणि कर्तृत्वं भोक्तृत्वं वर्तते। अतः अंशे जीवेपि कर्तृत्व भोक्तृत्वं भवतीति। पुष्टिः मर्यादा च भक्तेः भेदद्वयं वर्तते। जगतः ब्रह्मरूपत्वात् तस्य सत्यत्वं वर्तते एव। जगतः आविर्भाव तिरोभावौ सत्कार्यवादः, अविकृत परिणामवादः, अभिन्न निमित्त समवायि कारणवादश्च एते प्रमुखाः सिद्धान्ताः सन्ति। तथा ही सर्वदा सर्वभावेन भजनीयो ब्रजाधिपः तस्मात् सर्वात्मना नित्यं श्रीकृष्णः शरणं मम। ब्रह्मणा सह जीव जगतोः संबंध निरूपणे आचार्यैः उक्तं जीवः ब्रह्मणः सदंशः वर्तते। जगदपि ब्रह्मणः सदंशभूतमेव। अंशांशिनोः अभेदात् जीव जगतोः ब्रह्मणि च परस्परम् अभेदः वर्तते। भेदस्तु मात्रमिदमेव यत् जीवे ब्रह्मणः आनन्दांशः आवृत्तः चैतन्यांशश्च व्यक्तः भवति। जड़ जगति च आनन्दांशः चैतन्यांशश्च उभौ एव आवृत्तौ भवतः। वल्लभाचार्यस्य शुद्धाद्वैतवादे ब्रह्मणः कारणत्वं जगज्जीवयोश्च कार्यत्वं विविच्य ब्रह्म जीव जगतां शुद्ध तत्वानां ऐक्य प्रतिपादनं वर्तते। अतएव मतमिदं शुद्धाद्वैतवाद इत्युच्यते। सामान्यतया आचार्य वल्लभः प्रस्थान चतुष्टयं महत्वपूर्णं साहित्यं स्वीकरोति। तत्र उपनिषद, श्रुति प्रस्थानम, श्रीमद्भगवद्गीता, स्मृति प्रस्थानम, ब्रह्मसूत्रम, सूत्र प्रस्थानम, भागवत पुराणम, पुराण प्रस्थानम चेति। तत्वमीमांसा वल्लभ वेदांते प्रमेय तत्वम एकमेव ब्रह्मैव। तच्च ब्रह्म सर्वधर्म विशिष्टः सगुणः हेय गुणरहितः वर्तते। ब्रह्मणः शक्तिः माया तदभिन्नः जीवः ब्रह्मणः अंशः वर्तते। ब्रह्म जीव जगतोः निमित्त कारणं वर्तते। ब्रह्मणः रूपत्रयम् आधिदैविकम्, आधिभौतिकम्, आध्यात्मिकं च। आधिदैविकं नराकृतिः पुरुषोत्तमः, तदेव निर्गुण ब्रह्म इत्युच्यते। तस्य अप्राकृत गुणाः अनन्ताः सन्ति। षट् विशेष गुणाः उल्लेखनीयाः। ते च ज्ञानं, यशः, वीर्यं, वैराग्यं, श्रीः, ऐश्वर्यं चेति। आध्यात्मिकम् अक्षर ब्रह्म वर्तते। तदेव अपर ब्रह्म अभिन्न निमित्तोपादान कारणत्वात् कारण ब्रह्म पदवाच्यम। तथा ही उक्तम विस्फुल्लिंगा इवाग्नेर्हि जड़ जीवा विनिर्गताः सर्वतः पाणिपादान्तात् सर्वतो अक्षि शिरोमुखात्। अर्थात तद ब्रह्म शुद्ध अप्राकृत सत्वम स्वयं प्रकाशः देश काल अपरिच्छिन्नं वर्तते। अनेनैव अक्षर ब्रह्मणा जीवानाम् आविर्भावः भवति। अक्षर ब्रह्मणः चत्वारि रूपाणि सन्ति। अक्षरः, कालः, कर्म, स्वभावश्च। अक्षर रूपात् तत्र प्रकृति पुरुषयोः आविर्भावः भवति। ततश्च
त्रयोविंशति तत्वानाम आविर्भावो जायते। तृतीयात् अंतर्यामी ब्रह्मणः सर्वेषु जीवेषु व्यापकता भवति। ब्रह्म अंतर्यामित्वाद् एव अवतारं धारयति इति आचार्य वल्लभानां सिद्धान्तः। तत्र ब्रह्मा विष्णुः शिवः च तस्य अंतर्यामी ब्रह्मणः गुणावतारभूताः। मत्स्य कक्षपादयश्च लीलावताराः। तच्च ब्रह्म सर्वेषां विरुद्धधर्माणाम् आश्रयः वर्तते। तथा हि उक्तम् अविक्रियमाण एव आत्मानं करोतीति वेदान्तार्थः संगतो भवति विरुद्ध सर्वधर्माश्रयत्वं तु ब्रह्मणो भूषणाय। अस्मिन् मते 28 तत्वानि स्वीकृतानि। तेषु 25 तत्वानि सांख्याभिमतानि, कर्म, कालः, स्वभावश्च त्रीणि अन्यानि तत्वानि। जीवः जीवः अणुः वर्तते। अणु सन् अपि संपूर्णेऽपि शरीरे व्याप्तः भवति। स ब्रह्मणः अंशत्वात् तदभिन्नः। जीवे भगवतः षड्गुणानां तिरोभावः भवति। ऐश्वर्य तिरोधानात् स आश्रितः भवति। वीर तिरोधानात् दुखी भवति। यशः तिरोधानात् स निम्नः भवति। श्री तिरोधानात् संसार चक्रे निमग्नः भवति। ज्ञान तिरोधानात् अज्ञानी भवति, अहंकारी वा भवति। वैराग्य तिरोधानात् च आसक्तः भवति। प्रथम षड्गुणानां तिरोधानात् सः बध्नाति। अंतिम द्वयोः गुणयोः तिरोधानात् अज्ञानी भवति। अथ जीवे सच्चित् सत्त्वेपि आनन्दः निःशेषतया तिरोहितो भवति। यदा आनन्दस्य स्फुरणं जायते तदा जीवः ब्रह्मवत् विभुः ब्रह्मैव भवति इति। ब्रह्मविद् ब्रह्मैव भवति इति उपनिषदि उक्तं वर्तते। पुनश्च संसारे येऽपि जीवाः सन्ति परस्पर भिन्नाः एव। जगज्जीवौ ईश्वरस्य एव आत्मसृष्टिः वर्तते। जीवः यदपि सुख दुखादिकम् अनुभवति तत्सर्वं तस्यैव जीवस्य कर्मणां फलमेव वर्तते। आचार्य वल्लभः जीवान् 3 कोटिषु विभक्तवान्। प्रवाहः, मर्यादा, पुष्टिश्च। शुद्धाद्वैतेति पदस्य विग्रहः द्विविधः कर्तुं शक्यते। प्रथमं तावत् शुद्धं च इदम् अद्वैतं च इति कर्मधारयः। द्वितीयं शुद्धयोः अद्वैतम् इति षष्ठी तत्पुरुषः। उक्तं हि माया संबंध रहितं शुद्धमित्युच्यते। बुधैः कार्यकारण रूपं हि शुद्धं न मायिकम्। शुद्धाद्वैत पदे ज्ञेयः कर्मधारयः अद्वैतं शुद्धयोः प्राहुः षष्ठी तत्पुरुषं बुधाः। अतः वल्लभाचार्येण प्रवर्तिते शुद्धाद्वैत वेदान्ते ब्रह्म जीव जगतां च स्वरूपं वर्तते। संसारिणः जीवाः अविद्यासंबद्धाः संसारे निमग्नाः भवन्ति। मुक्त जीवाः ईश्वरानुग्रहेण सच्चिदानंद स्वरूपाः ब्रह्ममयाः च भवन्ति। ब्रह्म भावश्च मोक्षः नित्यमुक्तः इति उच्यते। जगत् स्वरूपम। जगत् ब्रह्मणः आधिभौतिकं स्वरूपं वर्तते। तच्च ब्रह्मणः स्वरूप परिणामत्वात् सत्यमेव यो ब्रह्म जानाति तत्कृते जगतः सर्वस्मिन्नेव वस्तुनि ब्रह्मणः व्यापकता वर्तते। आचार्य वल्लभ मते जगत् संसारयोः भेदः वर्तते। जगत् ही ईश्वरेच्छया
विलासेन वा आविर्भूतं स्यात्, परंतु जीवः अविद्याप्रभावेण कल्पनया वा देहाध्यासम, इंद्रियाध्यासम, प्राणाध्यासम, अंतःकरणाध्यासम इत्यादिना द्वैतम अनुभवति। ज्ञाने सति संसारस्य नाशः भवति, परंतु जगतः ब्रह्मरूपत्वाच्च तत् अविनाशी एव भवति। शुद्धाद्वैतवादानुसारेण जगदपि ब्रह्मजीववन् नित्यः मायया उत्पन्नस्य संसारस्य जगतो वा ब्रह्मनिमित्त कारणम् उपादान कारणम्, अतः ब्रह्म समवायी कारणम् इति उक्तम्। सच्चित् आनंद स्वरूपेण सर्वव्यापकत्वात् विद्या अविद्या च ईश्वरस्य मायाशक्तेः कार्यं विद्या पंचधा वर्तते। वैराग्यम, सांख्यम, योगः, केशव भक्ति च अविद्यापि पंचधा वर्तते। आत्मनः अज्ञानावस्था, अंतःकरणाध्यासः, प्राणानामध्यासः, इंद्रियाणामध्यासः, शरीरस्य अध्यासः इति। एतेषां पंचविध अविद्यानां विद्यया नाशे सति ब्रह्मानंदस्य अनुभवो जायते। कार्य कारण सिद्धान्तः। आचार्य वल्लभः अविकृत परिणामवादस्य प्रतिपादनं करोति। तत्र कारणम् अविकृतित्वे सति कार्यरूपेण परिणमते। ब्रह्म च अस्य जगतः कारणम् इत्युक्तं, तच्च ब्रह्मणः तादृशः एव जगद्रूपेण अविकृतः परिणामः भवति, यादृशः सुवर्णस्य भूषणाकारेण परिणामे सति अपि तस्य सुवर्णत्वं न मुञ्चते। अस्मिन् मते सृष्टि प्रलयौ आविर्भाव तिरोभाव रूपेण भवतः। आचार्य वल्लभ मते चेतना चेतन रूपेण जगतः द्विधा या सृष्टि सा ब्रह्मणः एव वर्तते। तथा ही द्विधा ही वेदांते सृष्टि भूत भौतिकम सर्वं ब्रह्मणः एव विस्फुल्लिंग न्यायेन एका अपरा वेदादिक्रमेण सा च अनाम रूपत्वेन अनभिव्यक्तिः सा जडस्यैव कार्यत्वात् तस्य जीवस्य त्वंसत्वेन एव न नाम रूप संबंधः। अणुभाष्ये उक्तं वर्तते। सृष्टेः यद नित्यत्वभानं तत् ब्रह्मणः आनंद चैतन्य गुणयोः अव्यक्तत्वाच्च भौतिक वस्तुनि चैतन्यस्य चेतन जीवेषु च आनंदस्य आवृतत्वात् सदंशेन जडाः पूर्वं चिदंशेन इतरे अपि। जगतः स्वाभाविकी सत्ता तो ब्रह्म रूपेणैव वर्तते। यदा ब्रह्म स्व आनंदांशं तिरोहति तदा चिदंशस्य व्यामोहिका माया जीवं तस्य स्वरूप भानं नैव संपादयति। तदेव जगदुत्पत्तौ हेतुः। सा च माया अविद्या उपादान प्रकृति ही पदवाच्या वर्तते। अपि च तत्र द्रव्यं माया प्रकृति ही अस्योपादानम् इति। अत्र जिज्ञासा जायते यत् किमर्थं ब्रह्म जगत् सृजति इति। अर्थात जगत् सृष्टेः प्रयोजनं किम्? अत्र आचार्यः विठ्ठलः वदति ईश्वरः स्वयं लीला संपादयितुं जगत् सृजति। परंतु आचार्य वल्लभः किंचित भिन्नं मतम् उपस्थापयति यत् हि सापेक्षमपि कुर्वन्ति ईश्वर इति माहात्म्यम्। अर्थात स्वमाहात्म्य प्रदर्शनार्थम ईश्वरः जगतः सृष्टिं करोति। तत्रापि ईश्वरस्य प्रयोजनं वर्तते स्वमाहात्म्य प्रदर्शनार्थम। अयम् ईश्वरः स्वभावः एव। तच्च ब्रह्म जगतः निमित्त कारणमपि समवायि कारणमपि निमित्त कारणं समवायि कारणं च ब्रह्मैव इति वक्तुं शक्यते। वल्लभाचार्य मतानुरोधेन ब्रह्मणः आधिदैविकं स्वरूपमेव जगतः, अतः जगन्नित्यं। जगति च
सतः विद्यमानत्वेपि चिदानंदम प्रच्छन्नम अदृश्यम व भवति। जगत ब्रह्मणः आविर्भावावस्था विद्यते। अतः अनयोः कारण ब्रह्म कार्य जगतोश्च अभेदः। कार्य रूपम जगत कारण रूपात् ब्रह्मणः एव आविर्भूतं वर्तते। अतः उत्पत्ति आविर्भावश्च विनाशश्च तिरोभावः। नाम उत्पत्तिर्नाम आविर्भावः विनाशो नाम तिरोभावः। अत्र आविर्भावस्य तात्पर्यं वर्तते अनुभवस्य विषयः, तिरोभावस्य तात्पर्यं तु अनुभवस्य अविषयः। तथा ही उक्तं वर्तते उपादानस्य कार्यं व्यवहारगोचरं या करोति सा शक्तिः आविर्भाविका तिरोभावश्च तद अयोग्यत्वम्। जीवाः त्रिविधाः भवन्ति। पुष्टिजीवा ये अनुग्रहाश्रिताः भवन्ति। मर्यादा जीवाः वेदोक्त विधिमनुसृत्य तत्तल्लोकान् प्राप्नुवन्ति। प्रवाह जीवाः जागतिक प्रपंचे रताः भवन्ति। अच्छा सांसारिक सुखवाप्तये यतन्ते। पुष्टि मार्गे जीवानां प्रवृत्तिः भगवद अनुग्रहेण एव संभवति। वल्लभाचार्यस्य पुष्टि मार्गः अनुग्रह मार्गस्यैव आधारभूतः सिद्धान्तः वर्तते। पुष्टि भक्तेः तिस्रः उत्तरोत्तरावस्थाः सन्ति। प्रेम, आसक्तिः, व्यसनञ्च। मर्यादा भक्तौ भगवत प्राप्तिः समदमादि साधनैः संभवति। तत्र पुष्टि भक्तेः लक्षणं वर्तते भगवत स्वरूपावाप्त्यतिरिक्तं जीवः फलान्तराकांक्षा विरहः भवति। पुष्टि जीवानां सृष्टिः भगवत सेवार्थमेव भवति। भगवत रूप सेवार्थम तत्सृष्टिर् नान्यथा भवेत् इति। प्रेम पूर्विका भगवत सेवा भक्तेः यथार्थ स्वरूपम वर्तते। भक्तिश्च प्रेम पूर्विका सेवा। पुष्टि मार्गानुसारेण पुष्टि चतुर्विधा भवति। प्रवाह पुष्टि अत्र जागतिक व्यवहारेण सह साधकः भगवत प्राप्तये प्रयत्नशीलाः भवति। मर्यादा पुष्टि अत्र विषयेभ्यः अनासक्तः भूत्वा श्रवण कीर्तनादिभिः भगवत भक्तौ अग्रेसराः भवन्ति। भक्ति पुष्टिः अत्र अनुग्रहं प्राप्य साधकाः भक्त्या सह ज्ञानावाप्तयेपि सन्नद्धाः भवन्ति। शुद्ध पुष्टिः अत्र साधकाः भगवत भक्तौ प्रेम्णि च निमग्नाः भवन्ति। आचार्य वल्लभः भक्तेः सोपानं मन्यते गुरु सेवा यथा ही श्वेताश्वतरोपनिषदि उक्तं वर्तते यस्य देवे परा भक्ति यथा देवे तथा गुरौ। संत सेवा यथा गरुड़ पुराणे उक्तं वर्तते सत्संगश्च विवेकश्च निर्मलं नयनद्वयं यस्य नास्ति नरः स्वअन्धः कथं न स्यात् कुमार्गः। ईश्वर सेवा अत्र नामस्मरणं स्वरूप सेवा च ईश्वर सेवा वर्तते। अनयोः एव प्राधान्यं वर्तते। नाम उपर्युक्तेषु भक्तिषु नामकरणस्य स्वरूप ज्ञानस्य प्राधान्यं वर्तते। स्वरूप सेवा क्रियात्मकः भावात्मकश्च उभयविधः भवति। बंध मोक्ष विचारः अविद्या माया विद्या माया इति माया द्विधा वर्तते। अविद्या माया जीवेषु भ्रांतिं जनयति येन जीवाः स्वचैतन्य स्वरूपं विस्मरन्ति। विद्या माया अज्ञाननाशिनी भवति। मोक्ष प्राप्तये मार्गत्रयाणाम् उल्लेखः क्रियते। ज्ञान मार्गः, भक्ति मार्गः, कर्म मार्गश्च। वेदान्तस्य विविध संप्रदायेषु विप्रतिपत्तिः दृश्यते। शुद्धाद्वैतवादानुसारेण अग्निहोत्रं दर्शपौर्णमासं पशुयागं चातुर्मासस्य सोमयागानुष्ठानेन मोक्षलाभः भवति। एतादृशः मोक्षः देवयान मार्गमनुसरति। ज्ञान मार्गस्य अनुष्ठानेन जागतिक पदार्थेषु ब्रह्मभावम् अनुभूय अक्षर ब्रह्मणि विलीयते।
ज्ञान मार्गिणः अक्षर ब्रह्म एव परम सत्ताम अनुभवन्ति। ब्रह्म ज्ञाने भक्तेः समन्वयः भवति चेत् जीवः परब्रह्मणे विलीयते। तत्र उत्तमा स्थिति या सा एव यत्र परब्रह्म स्वेच्छया एव जीवम् आविर्भावयति। तत्र उत्तमा स्थितिः सा एव यत्र परब्रह्म स्वेच्छया एव जीवम् आविर्भावयति। वल्लभाचार्य मते भगवत महात्म्य ज्ञान पूर्विका भक्तिरेव मोक्षस्य कारणं वर्तते। मर्यादा मार्गे ज्ञानेन मुक्तिः प्रतिपादितः, पुष्टि मार्गे च ईश्वरानुग्रहेण तथा ही मुक्तिस्तु भक्त्या इति भावः तथा निरुपाधि प्रतीतिरेव मुख्या नान्यत्। अस्तु तावत् इदानीं विषय संग्रहः प्रस्तूयते। वल्लभाचार्यस्य दार्शनिक सिद्धान्तः शुद्धाद्वैत नाम्ना प्रसिद्धः वर्तते। यत्र शंकराचार्यः अद्वैतवादस्य प्रवर्तने ब्रह्मजीवयोः पारमार्थिकम् अभेदं प्रतिपादितवान्, तत्रैव मध्वाचार्यः ब्रह्मणि जीवे जगति च पारमार्थिकाभेद प्रतिपादनेन द्वैतवादस्य स्थापनां करोति। रामानुजाचार्यस्तु विशिष्टाद्वैतवादस्य प्रवर्तनम् अकरोत्। तत्रैव वल्लभाचार्य मतानुसारेण जगत् ब्रह्मणः आविर्भाव दशा वर्तते। जीवः अणुः ईश्वरस्य विभुः वर्तते। अग्निस्फुल्लिंगवत् जीवः सर्वव्यापकः परन्तु सर्वज्ञः नास्ति। अस्मिन् पाठे मया आचार्य वल्लभ सिद्धान्तस्य वैशिष्ट्यं, जीवजगतोः ब्रह्मणस्य किं स्वरूपम्, अस्य दर्शनस्य ज्ञानमीमांसा, तत्त्वमीमांसा इत्यादिषु अनेकेषु विषयेषु विचारः कृतः। पुनश्च पुष्टिमार्गस्य किं स्वरूपं, भक्तेः वैशिष्ट्यम्, अस्मिन् मते एतत् सर्वमत्र विचारितं वर्तते। आशासे अयं पाठः भवतां भवतीनां च कृते लाभकरः भविष्यति इति शुभकामनया अत्रैव अवसाययामि। धन्यवादः। नमस्कारः।